श्रीकृष्णप्रेमिमहाप्रभुना विरचितायां श्रीकृष्णभक्तिरसोदयम् एकोनविंशोल्लासः। निशारम्भलीलाभाववर्णना। अथ बृन्दावने रम्ये वसन्तमलयानिले गोविन्दं द्रष्टुकामेव रजनी समुपागता। तथा निकुञ्जे राधायाः सख्यचित्रादयो मुधा राधिकां भूषयामासुः वस्त्राभरणभूषिताः। हंसाङ्कितक्षौमवस्त्रं धारयामास राधिकां प्रियेण चम्पकलता चित्राञ्च स्तनपट्टिका। कर्णयो कुण्डले चैव नासाग्रे नवमौक्तिकं ललाटे पारितत्याञ्च वेण्यां चूडामणिं तथा कण्ठे ललन्तिका चैव मुक्ताहारञ्च वक्षसि आवापाकञ्च भुजयोः करयो कङ्कणानि च सानन्दं धारयामासुः सख्यपरिवृताश्च तानि राधाङ्गसंयोगात् भवन्मण्डितानि च। लाक्षां तस्याश्चरणयोः नेत्रयो कज्जलं तथा ललाटे तिलकञ्चैव लिलेख शशिलेखिका। एवं प्रियाभिस्सानन्दं राधिका समलङ्कृता प्रतीक्षमाणा प्राणेशं निकुञ्जे समुपस्थिता। भुक्त्वा ततः पायसान्नं नन्देन सह माधवः वृन्दावनं निशारम्भे रणद्वेणुरुपागमत्। त्रिजगन्मोहनं कृष्णम् अवलोक्य व्रजस्त्रियः उत्तस्थुः युगपत्सर्वः पतिं पर्यजरंस्तथा। सुगन्धेन च शीतेन सलिलेन तथा सखी विशाखा प्रददौ पाद्यं गृह्णन्ति चरणौ हरेः। पीताम्बरं चोत्तरीयं कटिसूत्रं हिरण्मयं काञ्चीं च धारयामास गोविन्दं चन्द्रलेखिका। सौवर्ण्याङ्गुलीयानि वैडूर्यखचितानि च धारयामास ललिता कृष्णहस्ताङ्गुलीष्वपि। नानारत्नमयैर्हारैः कटकाभ्यञ्च कङ्कणैः कुण्डलाभ्यां तथा चित्रा भूषयामास माधवम्। तैलं राधा परिमलं निधाय शिरसि प्रभोः केशप्रसादनं चक्रे कृष्णप्रणयरूपिणी। मालतीं नूपुरस्थाने मल्लिकामणिबन्धयोः कर्णयो कर्णिकारञ्च मन्दारं भुजयोपरि। अशोकं चोत्तमाङ्गेऽपि कमलं च कराम्बुजे। एवं पुष्पमयैरेव भूषणैर्विविधैस्तथा गोविन्दं चम्पकलता भूषयामास सादरम्। हेमारुणश्यामशुभ्र पत्रवर्णैः सुमैकृतां राधिका महतीं मालां धारयामास माधवम्। कर्पूरकेसरयुतं मलयागरुचन्दनं लिलेपराधा कृष्णस्य भुजयो पृथुवक्षसि। सुगन्धै धातुभिस्तस्य चित्रं कृत्वा कपोलयोः कस्तूरीतिलकं पाले कज्जलं नेत्रयोस्तथा। अलक्तकं चरणयोः हरेः प्रकृतिरागयोः विलिखन्ती मुखं तस्य दर्शयामास दर्पणे। नानाविधानि भक्ष्याणि फलानि च ददौ प्रभो सात्विकं मधुरं पानं सुगन्धं मृतोपमम्। एला कर्पूरकस्तूरी जातिपत्रसमन्वितं लवङ्गकेसरयुतं ताम्बूलं हरये ददौ। मनोविनोद यंस्तां सां मन्दहासेन माधवः पीताम्बरधरश्रग्वी बभौ। निरुपमो हरिः। पार्श्वतस्तस्तु सख्यौ चामराभ्यां समन्विते उवाह पृष्ठचित्रा छत्रं रत्नमयं तथा वीणां वादयते राधा पुरतो मधुरं हरेः। मृतङ्कं तुङ्गविद्या च ललिता मुरलीं तथा लग्ना श्रुतिलयाभ्याश्च रङ्गां तु मधुरं जगौ। ननर्त चन्द्रलेखा च वणत्कनकनूपुरा सङ्गीतकुशलानां तु तासां प्रियतमो हरिः। हरन्मणकटाक्षेण बभौ स्मेरमुखेन च। एवं सङ्कीर्त्य गोविन्दं गोपिका भक्तिसंयुताः आरार्तिकं तथा चक्रुः गायन्तं च परस्परं। श्यामसुन्दर गोविन्दा जय गोपी मनोहरा कोटिमन्मथलावण्या जय प्रेम सुखप्रदा। अतथा गोपिका सर्वा भगवान् परिषस्वजे प्रेम्णा करुणया चैव स्वच्छन्तं गतिरीश्वरः। अथ गोपी प्राणनाथो राधा गोपी समन्वितः आसाद्य यमुनातीरं हंसनौकामुमोचः। तामारुह्यात गोविन्दो गोपीभिः सह राधया नावं तां चारयामास कालिन्दी सलिले शुभे। सुधांशु शीतप्रभया भूषिता यमुना तथा स्वकल्लोलकरैर्नावं कम्पयामास सुस्वरम्। ततो वरुह्य भगवान् कदम्बतरुमाश्रितः राधामाश्लिष्य वामाङ्गे ढोला मध्ये उपाविशत्। गोप्यास्तां स्पन्दयामासुः डोलिकां पुष्पभूषितां गायन्त्यो विविधैर्वाद्याः नृत्यन्त्यश्च मुदा तथा। पुष्पकन्दुकमादाय राधां विव्याध माधवः राधा विव्याध गोपिश्च गोप्यः सर्वाश्च माधवम्। एवं परस्परं विद्धा सुगन्धैः पुष्पकन्दुकैः सम्भ्रमात् बभ्रमुस्तत्र क्वणत्कनकनूपुरा। निपत्य कृष्णशिरसि अच्युते कुसुमकन्दुके तस्मिन् स्थितानि पुष्पाणि सङ्कीर्णान्यभवन् हरो। तदद्भुतं समालोक्य गोपिका राधया सह उच्चैः सञ्जाहसुप्रेम्णा कृत्वा हस्तविघट्टनं। हस्तौ गृहीत्वा हस्ताभ्यां गोपीनां व्रजभूषितः कुलालचक्रवत्तत्र गायन् बभ्राम माधवः। एवं लीलां मुकुन्दस्य निशारम्भे तु भावयेत्। अथ मध्य निशालीलां भक्त्या वक्ष्याम्यहं हरेः। एकोनविंशोल्लासैः समाप्ता।